श्रीगुरुभ्यो नमः ॐ तत्सत् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कविनामुपमश्ववस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः सीद विसीदसादनम् श्रीमहागणपतये नमः एकदन्तं महाकायं लम्बोदरङ्गजाननं विघ्नविनाशकं देवं हिरम्भं प्रणमम्यहम् हो गुरुर्ब्रह्मा गुरुर्विष्णुगुरुर्देवमहेश्वरः गुरुरेव परं ब्रह्मा तस्मै श्रीगुरवे नमः ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणि नमस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमस्तु ते शरनागतदीनार्तपरित्राणपरायणे सर्वस्यार्ति हरेदेवि नारायणी नमस्तु ते अथ श्रीमातङ्गीसहस्रनामस्तोत्रम् ओ ईश्वर उवाच श्रीनुदेवी प्रवक्ष्यामि साम्प्रतन्तत्वतः परं नाम्नां सहस्रं परमं सुमुख्यासिद्धये हि तम् सहस्रनामपाठीयः सर्वत्र विजयी भवेत् पराभव न तस्यास्ति सभायप्य महारणे यथा तुष्टा भवेत् देवी सुमुखी चस्य पाठतः तथा भवति देवेशी साधकः शिव एव सः अश्वमेधा सहस्रानी वाजपेयस्य कोटयः सकृत् पाठे न जायन्ते प्रसन्ना सुमुखी भवेत मतंगो अस्य ऋषिश्छंदो अनुष्टुप्ते विसमीरिता सुमुखी विनियोगः स्यात् सर्वसंपत्ति हेतवे ए वन्धात् त्या पठे दे तद्यच सिद्धी आत्मनः देविंग षोडश वारषिकिंग शवगतमद्विरसाघुरनीता हस्ताभिकलमल तीक्ष कर्तृका ध्यासपंकजे भगवती मुिष्टचंडा लिनी ओ सुमुखी शेमुषी सेव्या सुरसा शशिशेखरा समानस्या साधनी च समस्तसुरसन्मुखी सर्वसम्पत्तिजननी सम्मदा सिन्धुसेविनी सौम्या समारध्य सुधारसा सारङ्गा सवली वेला लावण्यवनमालिनी वनजाक्षी वनचरीवनि वनविनोदिनी वेगिनी वेगदा वगलस्थवलाधिका कालिकालप्रिया केलि कमला कलकामिनी कमला कमलस्था च कमलस्थकलावती कुलीनाकुटीला कांता कोकिला कलभाषिनी की कल कीरा केली करा काली कपालिन्पि का कालिका केशिनी चकुशावर्ता कौशाभिकव के प्रिया कालिकाशीमहाकालशङ्कशाकेशदायिनी कुण्डला च कुलस्था च कुण्डलङ्गदमण्डिता कुण्डपद्माकुमुदिनिकुमुदप्रीतिवर्धिनी कुण्ड प्रिया कुण्डरुचेः कुरङ्गनयनाकुला कुन्दविम्बालिनदनिकुसुम्भकुसुमाकरा काञ्चिकनकशोभाढ्यकनत्किङ्किनिकाकटिः कठोरकना का कौमुदी कंडवत कपर्दी कपठिनी कठिनी कलकंडिनी कीताकुम चुड़कुसुम्रिया कुंजरस्था कुंभ कुंभस्तनी कला कुंभ कांगाकर कदली कुशसायिनी कुपिता कोटरस्था च कंकाली कंदला लया। कपालवासिनिकेशिकम्पमानशिरोरु कुंकुम कुङ्कुमप्रेमधारिणी कुटुम्बिनी कृपायुक्ता क्रतुः क्रतुकरप्रिया कात्यायनी कृ काी कार्तिकी काम पत्नी कामदात्री कामवंदिता काम कामरूपा कामरति काम्या ज्ञान मोहिनी खेचरी खंजा खंजरी टेक्शनाखगा खरगाखरनादा च खरस्था खेलनप्रिया खरंशुः खेलनी खट्वा खरा खट्वाङ्गधारिणी खरखण्डिन्यपि ख्यातिः खण्डिता खण्डनप्रिया खण्ड प्रिया खंड खाद्या सिंधुस् खंडिनी गंगा गोदावरी गौरी गौतम्यपीच गो गौतमी गंगा गन गारुडी गा गा गुड़ध्वजा गीता गीत प्रिया ज्ञेया गुण प्रीतिर्गुरी गंड सदना गोकुला गोप्रता गुप्ता गो विक्रस्त गुंजिनी गज गोपीनी गोपी गोक्षा जय गिरी दुहिता गोगा गोकुलवासिनी घनस्तनी घन ऋचिर्गघनोघन स्वन घुकारिणी घुक्षकरी घुघुक परिवारिता घण्टानादप्रिया घण्टाघोटाघोटकवाहिनी घोररूपा च घोरा च घृतप्रीतिर्घृताञ्जनी गृता घृताचीघृतवृष्टिश्च गृता घण्टाघटघटावृता घटस्थाघटनाघातकरीघातनिवारिणी चञ्चरिकी चकोरी चामुण्डा चा चिरधारिणी चातुरी चपला चा चञ्चुश्चिता चिन्तमनिस्थिता चातुर्वर्ण्यमयी चञ्चुश्चोराचार्य चा चक्रवर्ती वधुश्चित्रा चक्रङ्गी चक्रमोदिनी चेतश्चरिचितवृत्तिश्चेतना चेत चेतनप्रिया चापि नीचम्पकप्रीतिश्चण्डचण्डलवासिनी चंडा चिरञ्जीवे नीतचिन्ता चिञ्चामूलनिवासिनी छुरिकाक्षत्रमध्यस्था छिन्द छिन्दकरी छिदा छुच्छुन्दरी छलप्रीतिच्छुच्छुन्दरनिभस्वना छलिनी छटा छद्मिनी छान्दसि छायाच्छरु छन्दकरित्यपि जयदा जयदातिजायिनी जलाज्जतुः जम्बुप्रिया जीवनस्था जीवनस्थाजङ्गमाजङ्गमप्रिया जवापुष्पप्रिया जप्या जगज्जीवजगज्जनिः जगज्जन्तुप्रधाना च जगज्जीवपराजवा जातिप्रिया जीवनस्थाजीमुतसदृशीरुचिः जन्याजनहिता ज्याया जन्म भुर्जम्भसि जवुः जयदा जगदावासा जायिनी ज्वरकृस्रजित् जपा च जपति जप्या जपाः जयिनी जना जालन्धरमयी जानुर्जालुका जप्यभूषण जगज्जीवमयी जीवा, जीवा जरत्कारुर्जनप्रिया जगति जननिरता जगच्छोभकरी जवा जगतित्रान् कृजङ्घा जातिफलविनोदिनी जातिपुष्पप्रिया ज्वालाजातिहा जतिरूपिणी जीमूतवाहनरुचिर्जीमूता जीर्णवस्त्रकृ जीर्णवस्त्रधरा जीर्णाज्वलति जलनाशिनी जगत्क्षोभकरीजातिर्जगत्क्षोभविनाशिनी जननी गृहवासिनी जनानुरागजानुस्था जलवासजलार्तिकृत् जलजाजलवेला च जलचक्रनिवासिनी जलमुक्ता जलारोहा जलजा जलप्रिया जला जलौका च जलं शो तथा जला विस्फुर्जी तवपुर ज्वलत्पावक शोभनी झिंझिलयि झिंझा झनत्कार करी जया झंझिझी झंपा झंपत्राश निवारिणी टंकर स्थाटी टंकर

ताम्रताम्रवती तन्तुस्तुन्दिलातुलसम्भवा तुलाकोटिसुवेगा च तुल्यकामातुलाश्रया तुनि तुनि तुम्बा तुल्यकालतुलाश्रया। तुमूला तुलजा तुल्या तुलदानकरी तथा तुल्यवेगातुल्यगतिस्तुलाकोटिनिनादिनी ताम्रुष्ठा ताम्रपर्णि च तमः संशोभकारिणि त्वरिताजरहातिरातारकेशितमालिनी तमोदानवती दानवती तामतालसानवती तमी तामसी च तमिस्रा च तीव्रतीव्र पराक्रमा तटस्थातिलतैलक्तारुनीतपनद्युतेः तिलतमा च तिलकृतारकाधीशेखरा तिलपुष्पप्रिया स्थाणुपत्नी स्थिरकरि स्थूलसम्पद्विवर्धिनी स्थितिः स्थैर्यस्थविष्ठा च स्थपतिः स्थूलविग्रहा स्थूलस्थलवत्ति स्थाली स्थलसङ्गविवर्धिनी दण्डिनि दन्तिनि दामादरिद्रादीनवत्सला देवादेववधूर्दित्या दामिनी देवभूषण दयादमवती दीनवत्सला दडिमस्तनी देवमूर्तिकरा दैत्यादारिणी दा देवता नता दोलाक्रीडा दयालुश्च दम्पती देवतामयी दशादीपस्थिता दोषा दोषः दोषकारिणी दुर्गा दुर्गार्तिशमनी दुर्गम्या दुर्गवासिनी दुर्गन्धनाशिनी दुःस्था दुःखप्रशमकारिणी दुर्गन्धादुविद्वन्ता दूरस्था दुर्वासिनी दरदामरदात्री च दुर्व्याधदयितादमी धुरन्धरा धूरिणा च धौरेयी धनदायिने धीररवाधरित्री च धर्मदाधिरमानसा धनुर्धरा च धमनी धमनि धूम्रवर्णा धूम्रपाना धूमला धूमोदिनी धुम्म नन्दिनी नन्दिनी नन्दा नन्दिनी हि नवीना नर्मदा नर्मनिमिर्नियमनिस्वना निर्मला निगमाधारा निम्नगानग्नकामिनी नीलानिरत्ननिर्वाणानिलोभा निर्गुणान्नतिः नीलग्रीवानिरिहा च निरञ्जनजमानवा निर्गुण्डिका च निर्गुण्डा निर्नशा नसिकाभिधा पताकिनीपताका च पत्रप्रीतिः पयस्विने पीना पीनस्तनिपत् पवनाशिनिशा मयि परापरपरा परा काली पारकृत्य भुजप्रिया पवनस्था च पवना पवनप्रीतिवर्धिनि पशुवृद्धिकरी पुष्पि पुष्टिवर्धिनि पुष्पिनिपुस्तक पेशी पाशकिपाश पंशु पंशुला पशु पटुपराश धारिणी पशिनी तथा पाप्नी पति पत्नी च पति तापति तापति पिशाची चिशाचघ्निशिता सनतोषिनी पानदा पान त्रिच पान दान करोद्यता पेय प्रसिद्धा पीयूषा पूर्णा पूर्ण मनोरथा पतंगा भा पतंगा च पुनह पुण्य पीवा परा पंकिला पंक मग्ना च पानिया पंजरस्तिता पंचमी पंच यज्ञ च पंचता पंच माप्रिया पीचुमन्दा पुण्डरीका पीकि पिङ्गललोचना प्रियङ्गुमञ्जरी पिण्डिपण्डिता पाण्डुरप्रभा प्रेतासना प्रियालस्था पाण्डुघ्नि फलिनी फलदात्री च फलश्रीफलभूषणा कारकारिणी रफारिफुल्लाफुल्लाम्बुजा नन्ना स्फुलिङ्गहा स्फीतमतिः स्फीतकीर्तिकरी तथा वालमायावलारातिर्वलिनी वलवर्धिनी वेणुवाद्या वनचरीविरञ्चि जनयत्यपि विद्याप्रदामहाविद्या या बोधिनी बुदाय बुद्धमाता चुद्धा च वनमलवती वरा, वरा वारुणी वीणा वीणा वादन तत् वीनोदीनी विनोदस्था वैष्णववी विष्णुवल्लभा विद्यावैद्यचिकित्सा विवशा विश्रुता विद्युघ व्यहला बेला वित्तदा विगतज्वरा वीरावाविवरिकारा बिम्बोष्ठिबिम्बवत्सला विन्ध्यस्थापरवन्द्या च वीरस्थानवरा च वित वेदान्तवेद्या विजया विजयप्रदा विरोगीवन्दिनी वन्द्या वन्द्यबन्धनिवारिणी भगिनीभगमालाच्च भवानी भवनाशिनि भीम भीमानना भीमा भङ्गुराभिमदर्शना भीमा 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 भिल्लीभिल्लधरा भीरुर्भिरुण्डाभिभयावहा भगसर्पिण्यपि भगा भगरूपाभगालया भगा भगासनाभवा भोगा भीरिझङ्करञ्जिता भीषणाभीषणा राबा बभगत्यहि भूषणा भारद्वाजा भोगदातृभूतिग्निभूतिभूषणा भूमिदा भूमिदा भ्रामरी भाला त्रीचभूमिपतिर्भदायिनी माता मनोहरा माया मानिनी मोहिनी महि महालक्ष्मीर्मदक्षिरा मदीरा मदिरालया मदोद्धता मतङ्गस्था माधवी मधुमर्दिनि मोदा मोदकरिमेधा मेध्या मध्याधिपस्थिता मोदिनी मध्या मैथुनोद्यता मूर्ध्वावती महामाया मायामहिममन्दिरा महामाला महाविद्या महामारिमहेश्वरी महादेववधूमान्या मथुरा मेरुमण्डिता मेध्विनी मिलिन्दाक्षि महिषासुरमर्दिनी मण्डलस्था भगस्था च मदीरारगगर्विता मोक्षदामुण्डमाला च मालामालाविलासिनी मातङ्गिनी च मातङ्गीमातङ्गतनयापि च मधुश्रवा मधुरसावन्धुककुसुमप्रिया यामिनी यामिनी नाथभूषया वकरञ्जिता यवाङ्कुरप्रिया या मा यवनी यवनार्दिनी, यमग्नियमकल्पा च यजमानस्वरूपिणि यज्ञयज्ञयजुर्यक्षि यशो निकम्पकाकारिणि यक्षिणि यक्षजननि यशोदायासधारिणि यस्सूत्रप्रदायामायज्ञकर्मकरित्यपि यशस्विनी यकारस्था भूयस्तम्भनिवासिनि रञ्जिता राजपत्नी च रमारेखरबीरना रजवतीरजचित्रा रञ्जनी रजनीपतिः रोगिणी रजनी राज्ञा राज्यदा राज्यवर्धिनी तथा रजतवासिनी रमनी रामवती रति रतोत्साह रोग, रोग कारिणी रंगरंगवती राग रागर रागर राग कृद रामिका रजकीरेवा रजनी रङ्गलोचना रक्तचर्मधरारङ्गी रङ्गस्था रङ्गवाहिनी रमारम्भाफलप्रीतिरम्भोरुरघवप्रिया रङ्गरङ्गाङ्गमधुरा रोदसी च महारवा रोधक वृत्रोग हंत्रीचा रूप वंदी वंदिष्टु तावंधुर वन धुककुसुमा धरा वंदी तावंद्या ता माना च वैद्रवी वेद विधा बिको पावी कपाला च विंकस्था विंकवत्सला वैदरवी लगन लगनाचा विधि विंककरि विधा शङ्खिनी शङ्खवलया शङ्खमलवति शमी शङ्खपात्राशिनि शङ्खस्वन शङ्खगला शशि शबरि शम्बरि शम्भुः शम्भुके शसराशिनि शवाश्यनवती श्यामा श्यामाङ्गी शमलोचना स्मशानस्था श्मशान च स्मशानस्थानभूषणा च शङ्खिनी शङ्खरो शरा शान्तिशान्तिप्रदा शेषा शेषाख्या शेषशायिनी शेषशोषिणि शेषा शौर्य शरी शापदा शापहाशापा शापन्था सदा शिवा श्रृङ्गिनी शृङ्गिपलभुक् शङ्करि शङ्करि शिवा शवस्था शव भुक् शान्ता शवकर्णशवोदरी शाविनी शव श्री शवा च शमशायिनी शवकुण्डलिनी शैवाशिकराशिशिराशिना शवकञ्ची सवन्ती सवन्ति शक्ति शन्तनु शवदायिनी सिन्धुसरस्वती सिन्धुसुन्दरी सुन्दरानना साधुसिद्धिप्रदात्री च सिद्धसि सरस्वती सन्तति सम्पदा संवच्छङ्की सम्पत्तिदायिनी सपत्नी सरसा सार्रा सुधा सुरासमांशशासना च समारध्य समस्तदा समाधिसामदासीमासम्मोहासमदर्शना सामति सामधा मा सावित्री सविधासति सा सवना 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 सारासवरासवरासमी सीमरासतता साध्वीसदृचि ससहायिनी सा हंसी हंस गति हंसी हंसज्वलनिचलयुक्ता हली नि हालिनी हाला हलश्रीर्हरवलभा हलाहलतीये विवर्धिनी हंतिर हंता हा हा हता कारिणी हंकारी हंकृतिर हंका ही, ही हा हिता हिता हीतिर्हेमप्रदाहाराराविणी हरिरसम्मता होराहोत्रि होलिका च होम होमहविर्हभिः हरिणि हरिणि नेत्रा हिमाचलनिवासिनी लम्बोदरी लम्बकर्णालम्बिका लम्ब विग्रहा लीला लीलावती लोला ललना ललितालता ललामलोचना लोभ्या लोलक्षी लपति लपत्नीलपति लम्पाल् लोपामुद्रालन्तिका लतिका लङ्घिनी लङ्घालालिमा लघुमध्यमा लघीयसी लघुदर्याल्लुता लुता विनाशिनी लोमशालोमलम्बी च लुलन्ती च लुलुम्पती लूलायस्थाबलहरिलङ्कपुरपुरन्दरा लक्ष्मीलक्ष्मीप्रदा लभ्या लासाक्षी लुलितप्रभा क्षणा क्षण चुक्षुक्षिणी क्षमा क्षाति क्षमा वती क्षा क्षादरी क्षेम क्षौम वृत्यांगना क्षया क्षाया करी क्षीरा क्षीरदा क्षीरसागरा क्षेम की क्षेयक क्षयकृक्ष क्षुद्रि का पातका मातुः सहस्रनामेदं सु मुख्या सिद्धिदायकं यः पठेत् प्रयतो नित्यं स एव स्यान्महेश्वरः अनाचारात्पठे नित्यन्दरिद्रोधनवान् भवेत् मूकस्याद्वाक्पतिर्देवीरोगिणीरगताव्रजत् पुत्रार्थी पुत्र मापनोति त्रिशुलोकेशुविश्वतम् बंध्यापी सूयते पुत्र विदुषा सद्रिशंगुरोह सत्यंच वहुदाभु यादगावस्च वहु दुग्धदाह राजा नह पाद नम्रास्युष्टस्य अरयसंशयन्ति मानसा संस्मृता अपि दर्शनादेव जायन्ते नरा नार्यपि तद्वशाः कर्ता हर्ताश्वयवीरोयते नत्र संशयः ययङ्कामयते कामन्तमाप्नोति निश्चितम्

विना सहस्रनाम्ना यो जपिन मंत्रं कदाचन न सिद्धिर्जायते तस्य मन्त्रं कल्पशतैरपि कूजवारे स्मशाने वा मध्ये यो जपेत् सदा कृतकृत्य सजायत्कर्ता रोगार्तो रोगार्तोऽर्ध्व निशायायः पठे दासनसंस्थितः सद्य निरोगतामेति यदि स्यान्निर्भयस्तदा अर्धरात्रे स्मशाने वा शनिवारे जपेन्मनुम् अष्टोत्तरसहस्रं तु दशवारं जपेत्ततः सहस्रनामचैतद्धि तदा याति स्वयं शिवा महापवन रूपेण घोर गोमायुना दिनी ततो यदि न भीति सैतदा दिहति वाग्भवे तदा पशु स्वयं गृहति चंडिका यथेष्ट वरंद प्रयाति सुमुखी शिवा रोचना गुरु खस्तूरी करपुरैश्च स चन्दनै न दिने श्रेष्ठे लिखित्वा भूर्ज पत्रके शुभ नक्षत्र योगे चक्रित मारुत सक्रियः कृत्वा संपातन वीदिन धारयत् दक्षिणे करे सहस्रनाम स्वर्णस्थं कंठे वाविजितेन्द्रियः विजितेन्द्रियः तदायं प्राणमेन मंत्री क्रुद्ध स्मृयते नरः दुष्टश्वापद जनुतुन्नन्नभि कुत्रापि जायते बालकानामियं रक्षा गर्भिणीनामपि प्रिये मोहनस्तम्भनाकर्षमारणोच्चाटनानि च यन्त्रधारनूनं नञ्जायन्ते सदकस्य तु नीलवस्त्रेऽभिलिखिते ध्वजा यदि तिष्ठति तदा नष्टा भवत्येव प्रचण्डाप्यरिवाहिनी एतज्जप महास्मलाटे यदिधारयत तद्विलोकन स्यु प्राणिन स्त किजपत्वश कि मन पुषिता एक तप्त पीवेत महाकवि पंडित महावादीजाते न

अनंतंच भवेत् पुण्यम पुण्यंच क्षयव्रजेत् पुष्करादिषु तीर्थेषु स्नानतो यत् फलं भवेत् तत् फलं लभते जन्तु सुमुख्या स्तोत्र पाठतः एतदुक्तं रहस्यन्ते स्वसर्वस्ववरानने न प्रकाशन्त्वया देवी यदि सिद्ध किञ्च विन्दसि प्रकाशनादसिद्धि स्यात्कुपिता सुमुखी भवेत् नाथपरतरो लोके सिद्धिदा प्रणिनामिह वन्दे श्रीसुमुखीं प्रसन्नवदनं पुर्णेन्दुबिम्बानन सिन्धूरङ्कितमस्तकमधूमदो लोलाञ्च मुक्तावलिं श्यामङ्कञ्जलिकाकरङ्करगतञ्चाध्यापयन्तीं शुकञ्जुञ्जापुञ्जविभूषं शकुरुनामामुक्तवेणीलतं इति श्रीनन्द्यावर्ततन्त्रे उत्तरखण्डे मातङ्गिसहस्रनामस्तोत्रं सम्पूर्णम् ओ तत्सत् ओ यदक्षरं परिभ्रष्टं मात्रहीनञ्च यद्भवेत् पूर्णं भवतु तत्सर्वं त्वत्प्रसादात्महेश्वरि ॐ तत्सत्